श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षट्पञ्चाशः सर्गः। तद्दृष्ट्वा सुमहत्कर्म कृतं वानरसत्तमैः क्रोधम् आहारयामास युधि तीव्रम् अकम्पनः। क्रोधमूर्च्छितरूपस्तु धून्वन् परमकार्मुकम् दृष्ट्वा तु कर्मशत्रूणां सारथिं वाक्यमब्रवीत्। तत्रैव तावत् त्वरितं रथं प्रापय सारथे यत्रैते बहवो घ्नन्ति सुबहून् राक्षसान् रणे। एतेऽत्र बलवन्तो हि भीमकायाश्च वानराः द्रुमशैलप्रहरणाः तिष्ठन्ति प्रमुखे मम। एतान्निहन्तुमिच्छामि समरश्लाघिनो ह्यहम् एतैः प्रमथितं सर्वं दृश्यते राक्षसं बलम्। ततः प्रजवनाश्वेन रथेन रथिनां वरः हरीन् अभ्यहनत् क्रोधात् शरजालैरकम्पनः। न स्थातुं वानराः सेकुः किं पुनर्योद्धुमाहवे अकम्पनशरैर्भग्नाः सर्व एव विदुद्रुवुः। तान् मृत्युवशमापन्नान् अकम्पनवशं गतान् समीक्ष्य हनुमान् ज्ञातीन् उपतस्थे महाबलः। तं महाप्लवगं दृष्ट्वा सर्वे प्लवगयूथपाः समेत्य समरे वीराः संहृष्टाः पर्यवारयन्। अवस्थितं हनूमन्तं ते दृष्ट्वा हरियूथपाः बभूवुर्बलवन्तो हि बलवन्तं समाश्रिताः। अकम्पनस्तु शैलाभं हनूमन्तम् अवस्थितं महेन्द्र इव धाराभिः शरैरभिववर्षः। अचिन्तयित्वा बाणौघान् शरीरे पतितान् सितान् अकम्पनवधार्थाय मनोदध्रे महाबलः। स प्रसह्य महातेजाः हनूमान् मारुतात्मजः अभिदुद्रावतद्रक्षः कम्पयन्निव मेदिनीम्। तस्याभिनर्दमानस्य दीप्यमानस्य तेजसा बभूव रूपं दुर्धर्षं दीप्तस्येव विभावसोः। आत्मानमप्रहरणं ज्ञात्वा क्रोधसमन्वितः शैलमुत्पाटयामास वेगेन हरिपुङ्गवः। तं गृहीत्वा महाशैलं पाणिनैकेन मारुतिः स विनद्य महानादं भ्रामयामास वीर्यवान्। ततस्तम् अभिदुद्राव
राक्षसेन्द्रम् अकम्पनम् पुरा हि नमुचिं सङ्ख्ये वज्रेणेव पुरन्दरः अकम्पनस्तु तद्दृष्ट्वा गिरिशृङ्गम् समुद्यतम् दूरादेव महाबाणैः अर्धचन्द्रैर्व्यदारयत् तत्पर्वताग्रमाकाशे रक्षोबाणविदारितम् विशीर्णम् पतितम् दृष्ट्वा हनुमान् क्रोधमूर्च्छितः सोऽश्वकर्णम् समासाद्य रोषदर्पान्वितो हरिः तूर्णम् उत्पाटयामास महागिरिमिवोच्छ्रितम् तम् गृहीत्वा महास्कन्धम् सोऽश्वकर्णम् महाद्युतिः प्रहस्य परया प्रीत्या भ्रामयामास संयुगे प्रधावन्नूरुवेगेन प्रभञ्जंस्तरसाद्रुमान् हनूमान् परमक्रुद्धः चरणैर्दारयत् क्षितिम् गजांश्च सगजारोहान् सरथान् रथिनस्तथा जघान हनुमान् धीमान् राक्षसांश्च पदातिगान् तमन्तकमिव क्रुद्धम् समरे प्राणहारिणम् हनुमन्तम् अभिप्रेक्ष्य राक्षसा विप्रदुद्रुवुः तमापतन्तम् संक्रुद्धम् राक्षसानाम् भयावहम् ददर्शाकम्पनो वीरः चुक्रोध च ननाद च स 14 सितैर्देहविदारणैः निर्बिभेद हनूमन्तम् महावीर्यम् अकम्पनः स तदा प्रतिविद्धस्तु बह्वीभिः शरवृष्टिभिः हनुमान् ददृशे वीरः प्ररूढ इव सानुमान् विरराज महाकायः महावीर्यो महामनाः पुष्पिताशोकसङ्काशः विधूम इव पावकः ततोऽन्यं वृक्षमुत्पाट्य कृत्वा वेगम् अनुत्तमम् शिरस्यभिजघानाशु राक्षसेन्द्रम् अकम्पनम् स वृक्षेण हतस्तेन सक्रोधेन महात्मना राक्षसो वानरेन्द्रेण पपात च ममार च तम् दृष्ट्वा निहतं भूमौ राक्षसेन्द्रम् अकम्पनम् व्यथिता राक्षसाः सर्वे क्षितिकम्प इव द्रुमाः त्यक्तप्रहरणाः सर्वे राक्षसास्ते पराजिताः लङ्काम् अभिययुः त्रस्ताः वानरास्तैरभिद्रुताः ते मुक्तकेशाः सम्भ्रान्ताः भग्नमानाः पराजिताः स्रवच्छ्रमजलैरङ्गैः स्वसन्तो विप्रदुद्रुवुः अन्योन्यम् प्रममन्थुस्ते
विविशुर्नगरं भयात् पृष्ठतस्ते सुसम्मूढाः प्रेक्षमाणा मुहुर्मुहुः तेषु लङ्कां प्रविष्टेषु राक्षसेषु महाबलाः समेत्य हरयः सर्वे हनूमन्तम् अपूजयन् सोऽपि प्रहृष्टस्तान् सर्वान् हरीन् प्रत्यभिपूजयतो हनूमान् सत्त्वसम्पन्नः यथार्हम् अनुकूलतः विनेदुश्च यथा प्राणं हरयो जितकासिनः चकर्षुश्च पुनस्तत्र सप्राणानपि राक्षसान् सवीरशोभाम् अभजन् महाकपिः समेत्य रक्षांसि निहत्य मारुतिः महासुरं भीमममित्रनाशनं यथैव विष्णुर्बलिनं च मुमुखे अपूजयन् देवगणास्तदा कपिं स्वयं च रामोऽतिबलश्च लक्ष्मणः तथैव सुग्रीवमुखाः प्लवङ्गमाः विभीषणश्चैव महाबलस्तथा इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 56 सर्गः।